ददातु विश्वे देवास यमादयन्तामो प्रतिष्ठाय नमः भगवते समिदा जनानां प्रतिधेनु विवायते मुखा सम्माज वायु प्रयामुद्यानः प्रभानवा सिरदेना कमचा शिरसे स्वाहा अमृतानां देवो हरतिं पृथिव्यां वैश्वानरमृता जातमग्निं कविकुं सम्राजपतिजनानां सन्ना पात्रं जनयन्त देवाः शिखायै वसटा मर्माणि ते वर्मणा साधयामि सोमस्वा राजामृतेनानुवस्तामा उरोर्वरीयो वर्मसे कृणोतु जयन्तं त्वानुदेवा वदन्तो कवचाय होम सचकृतविशदो मुखो विशदो राहुर्विशदस्वातः सम्भाव्यां धमति सम्पत्रे द्यावा भूमि जनयन्त देवया नेत्रत्राय वसटा मानसो केतनये मानायुज्यमानो गोपमानो हृदयपुरीरिका मानो वीरान् सर्वामिनो वदीरे अभिमुन्दा सदमित्वा हवामहे अस्त्राय हटः नित्यं भयं चन्द्रावदन्तं रत्नाङ्गल्पोज्वलाङ्गं प्रसुमिकवरां वीतिहस्तं कृतं फलासीनं समन्तास्ति परगणे व्याघ्रयतिं वसानं विश्वादं विश्ववन्दं निखिलवयरं मन्दिवक्त्रं त्रिनेत्रं शङ्करः भगवान् की जय। मानसो केतनै मानायुज्यमान गोपमानो श्रीवलीर्गा मानो वीरार्धुराविनो मधुरेरगुन्दा सदमित्वा हवामहे नमः पार्वते पतये हर हर महादेव शम्भो हरे ओम हरे प्रियाणां त्वा प्रियवदयं गवामहे निरीणां त्वा निरिवदयं गवामहे वसो ममाहमजानि गर्वलमा त्वमजाति गर्वलम्मा गायत्रे त्रिषु जगत्या नृपन्त्या सह प्रियदुष्या ककुसोचिवे सम्यन्दद्वा द्विपदा च चतुपदा त्रिपदा च चकड्वदा चतुर्दा च चतुर्जम्दाः सुजीवे सम्यन्दद्वा सातो माः स छन्दसा अभृता स प्रमारिकयः सप्तदैव्याः पूर्वे कामवन्तामनुदृशधीरा अन्वाले बिरेरद्यो नरस्मिन्ना च जाग्रतो दूरमुदयति दैवं तदुपद्या तदेवेति दूरङ्गमञ्ज्योतिका ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जैनकर्माण्यपसामणिगणो जगे गृणवन्ति विदधे कुदीरागतपूर्वं जगमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु प्रज्ञाय नमोदचेतो धृतिजज्योतिरन्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येदेदं भवतं भवनं भविगत्परिगृहीतममृतेन सर्वं येन जिगस्थायते सतोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् प्रतिष्ठिता रतना भाविवारः तस्मिन् स्थितगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु रतिरस्वादिवजन्मज्ञाने नीयते सुप्रवाचिनैव प्रतिष्ठं यदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तु हरे आमासारसेरिका पुरुषाः सहस्राक्षाः सहस्रपातः सभूमिं सर्वतस्कृत्वा चतुर्शतसाङ्गुलं पुरुषये वेदगुं सर्वं जलभूतं यशवाद्यं उतामृतपुसे सानो जलन्येनातिरोहति एतावानस्य महिमातो त्रायां सपूर्वा पादौ सविद्वा भूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्धौदयत्पुरुषा पादौ श्रेया भवत्पुनः ततो विपुन् विक्रामशासनानसने अभेततो विराट जायत विराजो अधिपूरुषः सजातो चरितवसा भूमि ततो पुरः तस्माद्ज्ञा सर्वभूता संवृतं मृगदाज्यं पशुता चक्रे वायुभ्या नारण्या ग्राम्या चले तस्माद्ज्ञा सर्वभूतरिचः सामानि जगिरे चन्दागुति जगिरे तस्मात् जायन्त जे केचो भया दता गावो अजगिरे तस्मात् जाता अजावयः तञ्जगम्बरे किवोग्रन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यादिकैचले चतुरुकं व्यततो मुखं किमस्यासीत् किं बाहो किमोरो पादा उचेते ब्राह्मणो च मुखमासीत् बाहो राजन्यः कृताऊरु तदसि जतवस्या प्रतिभागं शूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्रान्वायुष प्राणच मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुं श्रीष्णोर्योः समवर्ततात् पृथिव्यां भूमृदिशः श्रोत्रान्तरालोकान्यगर्भयन्नाजद्गुरुगेण हविका देवा जगिमतन्वता वसन्तो स्यासीता जङ्ग्रेत्महिमाः सरसवे सप्ता स्यासन् परिदय श्रीशतसमजनात् देवा जगयं तन्वाना अधुरमन् पूर्वकं
समाजनेन जगमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नाते अनागं महिमानः सचन्त यत्र पूर्वे स्वाद्याः सन्ति देवाः अर्घ्यासंवृता पृथ्वीरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टापि तद्रूपमेति तन्मर्तस्य देवापाजानमरे वेदाहमेतं ब्रह्माहन्तमादित्यवर्णं तमसा परता तमेव विदित्वातिमृतमेति नान्यः पन्था विजयनाय बहुधा विजायते तस्य योनिं परिपसन्ति धीरा तस्मिन् देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मण जनयन्तु देवा अग्रे तदब्रुवन्नाज स्वैवं ब्राह्मणो विद्यात स देवा असन्वसे श्रीशते लक्ष्मी च पत्न्यां महोरात्रे पार्श्वे नक्षत्राणि रूपमसिनो व्यातं माष्टन्निदानं मैकाणं सर्वलोकं मैकाण हरिः ॐ आसो सितानो भृगवो न भीमो घनघनः चोबणचरिकणे नाम संक्रन्दनो निमिक एकवीरः शतकं सेना अजयसाकमिन्द्रः संक्रन्दनेन निमिकेण दृष्णादकारेण दुशवनेन दृष्णातदिन्द्रेण जयततादिमुयुधो नरायिकुतेन विनाशयवते सनिगङ्गि व्यवसे सकुं धृता सयुत इन्द्रो गणेन सकुं धृता सोमपाभाव सदुग्रधन्वा प्रदीता विरता बृहस्पते परिधीयारथेन रक्षोहामित्रामपवादमानः प्रवजन्लसेनातार्णो जुदा जयन्नस्माकमेत्यपिता रथा नामा परविज्ञायस्तवीरः प्रवीरः सयत्वान्माजी सयमानवग्रहः अभिवीरो अभिसत्वासहो जयत्रविन्द्रतमादित्रगोपिता गोत्रविदङ्गोपितं भद्रबाहुं जयन्तपद्मनं तमोदसाय इमगुं सजाता अनुवीरयदुमिन्द्रगुं सखायो अनुसगुन्द्रवदं मा अभिगोत्राणि सहसा गाहमानो दयो वीरः शतमन्युरिन्द्रः दुशवनः पृतना काटयुधोऽस्माकगुं सेना अवसु प्रयुसो इन्द्र आसान्येता बृहस्पति दक्षिणा यज्ञः पुरयेतु सोमा देवसेना नाम विभञ्जते नाम जयन्ते नाम मरुतो जन्त्वग्रह्मा इन्द्र च विष्णो वरुणस्य राज्ञा आदित्यानां मरुतं ब्रह्मा महामनसा भुवन च वानां गोको देवाना जयतामुदसाता उदजनवन्नायुधानस्तवानां मकानां मनागुं चेयुङ्कृतान्वादिनां वाजिनान्योत्रधाना जयतां जन्तु गोकापमिन्द्रातमृते पुत्वजे कुस्माकं जायिकवस्थातयन्तो अस्माकं वीरा उतरे भवन्तु स्वां देवा अवतावेको सम्प्रतिलो वयन्ते ग्राणङ्गान्यापवे परे अभिप्रेशोकैरन्धेनामित्रास्तमसा सतन्तामा अवशिष्टा परापत सर्वे ब्रह्म सगुंसिते गच्छामित्रान् सुमामेकाङ्कं चलोचिकाः प्रेता जयता नर इन्द्रो वः सर्म च चतुर्ग्रावः सन्तु बाहवो नादित्या जता सचा असोजा सेना मरुतः परेकामभेदिना ओजसा प्रथमाना ताम्बूहतमसाव्रतेन जतामि अन्यो अन्यन्न जानन् प्रमाणः सम्पदन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरति सर्वजगतो पुष्पाः सर्वजगतो मर्माणिते वर्मणा चादयामि सोमस्वाराजा मृतेनानुवसां उरोर्वरीयो वर्णते कृणोतु जयन्तन्त्वानुदेवा मदन्तो हरिः ॐ मा विभ्राट्यवतु सौम्यं मध्वायुगतपता प्रभुतं मा वातज्योतो जो अविरक्षित्वना प्रजाः पुभोगवरुदा विराजते उदुग्यं जातवेदात्मनेहं तिकेतवादिते विद्वाय सूर्यं मा जेना पावकतिशसा पुण्यर्टन्तुनानुत्वं भरणपश्यसि दैत्यावदलो आगतगुं रतेन सूर्यस्त्वा मध्वायकं समञ्जाते तं प्रगन्धायं वैन सिद्धं देवानां मातं प्रणता पूर्वता विशदे मता ज्येष्ठतां तिम्बैकगुं सर्वदं मा प्रतीचेनं प्रजनन्दो हसे दुनिमासु तमनुयासु वर्धसे अयं वैनचोदय वृत्तिगर्भा ज्योतिर्हरायो रजसो विमाने मम पागुं संगमे सूर्यसतिसुना विप्रामति वीर्यन्ते चित्रं देवानाम् उदगादनि कञ्चजुमित्रस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतदुपच आनयिडा विविधते सुतते नरः सपिता देवयेतु अपि गतानो वसुतानो विस्वन्तगतविपित्वे मणिकाजगतविजान्नुदगा अभिसूर्यः स्रवन्तलिन्दते वसे तरणिर्सुतुभासिरोचनं मा तत्सूर्यसदेवतं महिमद्या कृतो विततगुं सञ्जवारा जदेदयकारिता कससादानाद्रेवा संस्कृते सिमस्वेतं मित्रचवर्णस्यां चक्षे सूर्यो रूपं कृते द्योरुपस्ते नमन्दुसपाद्यः कृष्णमन्य वरिता संवरन्ति वनमासि सूर्यबलादित्यास्ते सतो महिमा
पनसदेव महासे पटोत्सर्वा महासे सदादेव महासे मन्नादेवानां सौर्यः पुरोहितो विभुज्योतिरद्राभ्यं श्रायन्तैव सूर्य विश्वेदिन्द्रस्य वसूनि जाते जनमान ओजस प्रतिभागन्नदीद्धिमा अद्यदेवा उदिता सूर्यसर्वं रसापिता निरवजाता तन्नो मित्रो वरुणो महामामदेवयसन्तो भूतवेदवे उदयोः कृष्णेन रजसा वर्तमानो निवेशयन्नमृतं व्रतं चाहिरण्येन सवितारतेना देवो जाति भुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्नवावतोतैकवे नमः बाहुव्यामुदते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तयान सन्वासन्तमया गिरिसन्ता विचाकसे जामिकं गिरिसन्तास्ते विवर्गतवै शिवाङ्गिरिततां कुरुमायि पुंसीः पुरुखं जगता शिवेन वचसा त्वा गिरिसा च वदामसि जतानः सर्वविजगते ब्रह्मसोना सदा देवोचतशिवतार्तमोदयो विभगायि चतुर्वाज्यं वयं द्रवाच जातु धान्योदराचिः परासुवा असोजसाम्रो अरुणमुतम बृहसुमङ्गलाय चेन गुङ्गृता वितो दिक्लुजिता सहस्रतो वेकाङ्गेणैमये असोजो वसप्रतिनीलग्रीवो विलोहिता उतेनङ्गोपा हरिसन्नदिसन्नुदार्या सदिष्टो मिडयाति नः नमो सुनीलग्रीवाय सहस्राक्षाय मीडुके अतो जेयसुवानो देवकरन्नमः प्रपञ्चधन्वसमवयो राज्ञोर्जाम्मा जासते असैकवः पराता भगवो वपाभिजन्तनो प्रतिनो विसर्यो बाणवाहुता अने सन्नसजायिकवः पुरसनिगङ्गदे जाते तिर्मे दुष्टमासे बभूवते परिते धन्वनो हे तिरस्मान् विनतु विश्वदा अतो जायिकुदि सवाले अस्मन्निदे हितं मा अवतत धनुषकं सहस्राक्षसदे बुधे निशेषशल्यानां मुखा शिवो नः सुमना भवा नमस्काराय नाथाय दिष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महन्तमुतमानो अर्भकं मानो चन्दमुतमानो कितं मा मानो बले पितरं मोतमानो प्रियसन्नो रुद्रलीलिका मानसो केतनये मान आयुकिमानो गोपमानो स्वैपुरीलिका मानो वीरानुद्रमामिनो नमो हिरण्यवाहवे सेनाने दिशाञ्जपतये नमो नमो ऋषेभ्यो हरिकेशेभ्यः वसूनां नमो नमः सकुञ्जराय देवदेवतीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो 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 अभिषाद्यायनानां पतये नमो नमः भवसेते जगदानां पतये नमो नमो रुद्राय पिताय क्षेत्राणां पतये नमो नमः सूताय हन्ते बलानां पतये नमो नमो रोहितास्तपते वृक्षाणां पतये नमो नमो औषधीनां पतये नमो नमो मन्त्रिणे कक्षाणां पतये नमो नमः वृक्षोकाय कन्दरे पतये नमो नमः कृष्णाय धावते सर्वाणां पतये नमो नमः व्याधिनीनां पतये नमो नमो निकङ्गिणे ककुवाहस्तेनां पतये नमो नमो विचेरवे परिचराय हिरण्यानां पतये नमो नमो वञ्चते परिवञ्चते दायूनां पतये नमो नमो निकङ्गिणे कुरुते दुष्टानां पतये नमो नमः श्रीकायभ्यो जिगागुंसतां पतये नमो नमः शिवभ्यो नमो नमः श्रीगिणे गिरिचराय कुलञ्चानां पतये नमो नमः कुम्भ्यो धन्वाय वसवो नमो नमः धन्वानेभ्यः प्रतिदाने विचवो नमो नमः श्रीभ्यो श्रीवसवो नमो नमो वृषभ्यो विदसवो नमो नमः सपदभ्यो जायवसवो नमो नमः सयानेभ्यः आसीने वसवो नमो नमः त्रिशवो नावसवो नमो नमः सभाभ्यः नमो नमः स्वयभ्यो सपदिवसवो नमो नमः अभ्यादिनेभ्यो विविजन्ते वचवो नमो नमः वचवो नमो नमो गणेभ्यो गणपति वचवो नमो नमो भ्रातेभ्यो भ्रातपति वचवो नमो नमो कृतेभ्यो कृतपति वचवो नमो नमो विरूपेभ्यो विश्वरूपे वचवो नमो नमः सेनाभ्यः सेनानि वचवो नमो नमो रथिभ्यो रथि वचवो नमो नमः चक्रव्याध चैत्र वचवो नमो नमो वाद्योल्वके वचवो नमो तक्षकेभ्यो रथकारे वचवो नमो नमो कुलालेभ्यः कर्मारे वचवो नमो नमो विकादेभ्यो पुंजिष्टे वचवो नमो नमो कृणिभ्यो भृगयो वचवो नमो नमः नमस्तेभ्यो स्वपति वचवो नमो नमो भवाय च पुत्राय च नमः सर्वाय च पशुपतये च नमः नीलग्रीवाय च सिद्धिगणाय च नमः कमलदने च विद्यकेताय च नमः सहस्राक्षाय च धन्वने च नमो गिरिसाय च शिविष्टाय च नमः वीरभृताय च नमः वामनाय हरस्वाय च वामनाय च नमः वेति च प्रगीयते च नमो वृद्धाय च वृद्धे च नमः ज्ञानप्रदमाय च नमः सवेताजिराय च नमः सिद्ध्याय च सिद्ध्याय च नमः ऊर्ध्याय च वसन्याय च नमो नादेयाय च वैसन्याय
ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो माध्याय च प्रगल्भ्याय च नमो नगन्याय च बुद्ध्याय च नमः सोभ्याय च प्रसभ्याय च नमः ज्ञानाय च क्षेम्याय च नमः सौभ्याय च परस्याय च नमः पूर्वभ्याय च कल्वाय च नमः मन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुरेणाय च असुराय च नमः सूराय च वेदिने च नमो बिल्विने च कवचिने च नमो बर्मिणे च वरवतिने च नमः श्रुताय च सेनाय च नमो दुन्दुभ्याय च रण्याय च नमः निघ्नवे च प्रसाय च नमो निखण्डने च कुदिमते नमस्ते कवे च विदिने च नमः स्वागताय सुधर्मने नमः काट्याय च नीकाय च नमः कुल्याय सरस्याय च नमो नादेयाय च नीताय च नमः कुप्याय च भट्टाय च नमः विद्याय तप्याय च नमः विद्याय च विद्याय च नमः बरख्याय च बरख्याय च नमः भात्याय च रेख्याय च नमः भात्याय च भातुभाय च नमः सोमाय च रुद्राय च नमः ताम्राय च हराय च नमः संगमे च पदुपतये च नमः भीमाय च नमः ग्रेवदाय च दूरेवदाय च नमः नेताय च नमः वृक्षेभ्यो वलिकेभ्यो नमस्काराय नमः संभवाय च मयो भवाय च नमः शंकराय च महेश्वराय च नमः शिवाय शिवधराय च नमः पार्याय च वार्याय च नमः प्रतनाय च उत्तरणाय च नमः तिथ्याय च उदयाय च नमः सत्याय च भेद्याय च नमः शिष्टाय च रोज्याय च नमः शिलाक्षणाय च नमः कपड़े च पदकेशाय च नमः प्रत्याय च नमः वज्राय च गोष्ठ्याय च नमः तत्प्याय च गेशाय च नमः विजयाय च वेक्याय च नमः काट्याय च गौरेशाय च नमः सुस्याय च हरित्याय च नमः पागुण सभ्याय च लस्याय च नमः लोभ्याय च लभ्याय च नमः उर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः विघ्नाय च आकीदते च प्रकीदते च नमः धनत्वसवो नमो नमो वाहाकिलकेभ्यो देवानां कुङ्गुदेभ्यो नमः नमो नमः नेते त्राते सबलदैव आसं प्रजानां देकां पशूनां भीर्मारुं मोचना किञ्चन मोदा हिमारुद्राय तपसे कप्रतिने च द्वेराय प्रवरामहे मते दता समद्वजे सौदे समन्मनामे अस्मिन्नापुरं मा जाते रुद्र शिवा तनुः शिवा स्वाभेकजे शिवा रुद्रभेकजे यानो मृडजीवसे परिणो दुसे त्रिवृत्त परित्वे कस्य दुर्भद्रगायो अवस्थिराम सममेतो कायतनयाय विनाडं नमस्कारं समचानाना परिणे तुच्छाय दानिदाय जन्मसाना आचारा विनाकं विदागये विकृतरो हिता नमस्ते भगवादाते सहस्रं हेते ओं जस्मानि वापन्तु ताः सहस्राणि सहस्रतो भावये तासां मीतानो भगवा प्राचीनां काग्रे असंख्याता सहस्राणि ये रुद्रादि भूम्यां माते काकं सुदेवजने वदन्वानि तन्मसे वज्रडेन्द्रके भवादिते काकं सहस्रयोजने वदन्वानि तन्मसे नीलग्रीवादिगण्डादिवां रुद्राप्सुताते काकं सुदेवजने वदन्वानि तन्मसे नीलग्रीवादिगण्डास्रवालाचमाजाते काकं सुदेवजने वदन्वानि तन्मसे नीलग्रीवा विलोहिताते काकं सुदेवजने वदन्वानि तन्मसे हे भूतानां मध्यवदयो विचिकादाक प्रतिनाते काकं सुदेवजने वदन्वानि हे तन्मसे पदं परिरक्षे आयुधाते काकं सुदेवजने वदन्वानि तन्मसे तीर्थानि प्रचरन्ति त्रिकातानि गङ्गणाते काकं सुदेवजने वदन्वानि तन्मसे यज्ञे विविद्यन्ति पापेषु भुवितो जनानां ते काकं सुदेवजने वदन्वानि तन्मसे तावन्तश भूयागं सतर्दो वितसे ते काकं सुदेवजने वदन्वानि नमोतु तन्मसे रुद्रेभ्यो जय देवी जय काम्बलिकविकवः तेभ्यो दश प्राचे दश दक्षिणा दश प्रचेचे दशोचे दशो द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते चन्द्रमो जशनो द्वेष्टतमे काम्यं वेदनमः नमोऽस्तु रुद्रेभ्यो ये कर्के ये काम्बातैकवः तेभ्यो दश प्राचे दश दक्षिणा दश प्रचेचे दशोचे दशो द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते दर्शनो द्वेष्टतमे काम्यं वेदनमः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां ते कामन्नविकवः तेभ्यो दश प्राचे दश दक्षिणा दश प्रचीचे दशोचे दशो द्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृडयन्तु ते चन्द्रमो जशनो द्वेष्टतमे काम्यं वेदनमः ॐ वयगुं सोमव्रते तव मनस्तनुं विवृतः प्रजावन्ता सचे महे एकते रुद्रभागः सहस्रलिकया तन्दुसत्त्वा स्वाहैकते रुद्रभागः आकुष्टे मधुपदे अवरुद्रा मदीयमय्यवाच त्र्यम्बकं ददनो वयस्करदाना श्रेयस्करदानो वयसायः वेकजमसि वेकजङ्गमे स्वाय पुरुगाय वेकजं सुखं वेकाय वेके त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं
पुष्पकं जगामहे सुगन्धिं प्रतिवेदनम् उर्वारुकमिव वन्दनादित्यो मुखीयमामुतः एतदेतदेवसन्तेन परो मूर्जमतोते अवततन्वा विनाकपसाकृति आसा अयिगुं सन्नः शिवोते त्रायुकं जमदग्नेः कश्यपस्यतायुकं जदेवे सुत्रायुकं तन्नो असुत्रायुकं शिवो नामासि सुते पिता नमस्ते अस्तु मायिगुंसे निवृतयाम्यायुके नाद्याय प्रजननाय सुभोगाय सुप्रजाय सुवीर्याय हृदयेन भवन्तग्राभ्यामे मन्युना महादेववन्तः प्रसवेनोग्रं देवा मनुष्युना वसिष्ठानु सिंहीनुकोशाभ्याम् उग्रलोहितेन तवं सौभटेन्द्रेन्द्र प्रकीर्णो मरतो बलेन साध्याः महादेव सर्वशिवष्टो अश्वरूपते पुरीतताय आयासाय स्वाहा आयासाय स्वाहा संध्याय स्वाहा व्यासाय स्वाहा ध्यासाय स्वाहा सोचते स्वाहा सोचमानाय स्वाहा लोकाय स्वाहा तपते स्वाहा तपते स्वाहा तप्यमानाय स्वाहा तप्ताय स्वाहा कर्माय स्वाहा निगते स्वाहा वियाते स्वाहा भेगजाय स्वाहा जमाय स्वाहा तगाय स्वाहा तवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मज्ञाय स्वाहा विश्वेभ्यो स्वाहा द्यावा पृथिव्याग्वं स्वाहा महाभारतस्य मे प्रसवस्य मे प्रयतिस्य मे प्रसिद्धिस्य मे धीतिस्य मे क्रतुस्य मे स्वरस्य मे शौकस्य मे श्रवस्य मे श्रुतिस्य मे ज्योतिश्च मे स्वस्य मे जगेन कर्वन्तां प्राणश्च मे पानश्च मे ज्ञानश्च मे सुच मे चित्तं च म आदिर्यतं च मे वाक्च मे मनश्च मे चक्षुष मे श्रोतं च मे ततश्च मे बलं च मे जगेन कर्वन्तां ओजश्च मे सहच म आत्मा च मे तनु च मे सर्व च मे कर्म च मे गानि च मे तेनि च मे परगुंधि च मे शरीराणि च म आयु च मे जरा च मे जगेन कर्वन्तां ज्येष्ठं च म आधिपत्यं च मे मनुष्य च मे भाव च मे मच मे बच मे जेमा च मे महिमा च मे बलिमा च मे प्रतिमा च मे दधिमा च मे प्राग्धिमा च मे मृदं च मे वृद्धि च मे जगेन कर्वन्तां सत्यं च मे श्रद्धा च मे जग च मे धनं च मे विश्वं च मे महः च मे संज्ञा कीरा च मे मोदश्च मे जातं च मे जनिक्यमानं च मे श्रुतं च मे सुकृतं च मे ज्ञेन कर्वन्तां ऋतं च मे मृतं च मे यक्षं च मे नामय च मे जीवातु च मे दीर्घायुतु च मे नमितं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जगेन कर्वन्तां धन्ता च मे धरता च मे क्षेम च मे धृति च मे विश्वं च मे महः च मे संभि च मे ज्ञातं च मे सु च मे प्रसु च मे शीलं च मे लय च मे जगेन कर्वन्तां सं च मे मयं च मे प्रियं च मे मुखाम च मे काम च मे सोमन च मे भग च मे द्रविणं च मे भद्रं च मे श्रेयस च मे वसीयस च मे दश च मे जगेन कर्वन्तां ऊर्ज च मे सूर्यता च मे पयस च मे रस च मे घृतं च मे मधु च मे शक्ति च मे सपीति च मे कृषि च मे वृषि च मे जयतं च महोदिद्यं च मे जगेन कर्वन्तां रहि च मे राय च मे पुष्टं च मे पुषि च मे विभु च मे प्रभु च मे पूर्ण च मे पूर्णतरं च मे कुयवं च मे चितं च मे तं च मे चु च मे जगेन कर्वन्तां विदं च मे वेदं च मे भूतं च मे भविकं च मे सुगं च मे सुगतं च मे धं च मे हृदि च मे मत च मे कलिति च मे मति च मे सुमति च मे येन कर्वन्तां प्रिया च मे जवा च मे माका च मे तिला च मे मुदगा च मे कल्वा च मे प्रियव च मे नवा च मे श्यामा माका च मे नेवारा च मे गोधूमा च मे मसूरा च मे जगेन कर्वन्तां अस्मा च मे मृत्तिका च मे गियश्च मे पर्वतः च मे सिकता च मे वनस्पतय च मे हिरण्यं च मे श्यामं च मे लोहं च मे शेषं च मे त्रिपु च मे जजेन कर्वन्तां अग्निश्च मे आपश्च मे वेदश्च मे ओदयश्च मे
कृतपट्या च मे कृतपट्या च मे ग्राम्या च मे प्रसवारण्यं च मे वितं च मे मिति च मे भूतं च मे भूति च मे भगवन्तं वसुश्च मे वसति च मे कर्म च मे शक्ति च मे अर्थ च मे हेम च मे विद्या च मे गति च मे जगेतुं अग्नि च मे इंद्र च मे सोम च मे इंद्र च मे संहिता च मे इंद्र च मे सरस्वती च मे इंद्र च मे दूका च मे इंद्र च मे बृहस्पति च मे इंद्र च मे भगवन्तं पिता च मे इंद्र च मे वरुण च मे इंद्र च मे दाता च मे इंद्र च मे त्वष्टा च मे इंद्र च मे मरुतः च मे इंद्र च मे च मे देवा इंद्र च मे येन गर्भन्ताम् पृथ्वी च मे इंद्र च मे अंतरिक्ष च मे इंद्र च मे देव च मे इंद्र च मे समाज च मे इंद्र च मे नक्षत्राणि च मे इंद्र च मे दिशा च मे इंद्र च मे येन गर्भन्ताम् अग्नि च मे रश्मि च मे दाव च मे अधिपति च मे उपाग्नि च मे याम च मे इंद्र वायु च मे मैत्रा वरुण च मे आसुन च मे प्रतिप्रधान च मे शुक्रं च मे मन्थि च मे येन गर्भन्ताम् आग्र्या वैश्वदेव च मे ध्रुव च मे वैश्वानर च मे इंद्राग्नि च मे महावैश्वदेव च मे मरुतिया च मे निकेवल्या च मे सावती च मे सारस्वत च मे आदेवत च मे आरयोदय च मे येन गर्भन्ताम् त्रुसत् च मे चमसा च मे वायव्यानि च मे द्रवणकर च मे ग्रावाण च मे दिगमणि च भूतभृशं च आदि च मे वेद च मे भवित च मे स्वगाकार च मे अविता च मे स्वगाकार च मे जगेन गर्भन्ताम् अग्नि च मे इंद्र च मे अर्क च मे सूर्य च मे प्राण च मे स्वमेध च मे पृथिवी च मे दिति च मे दिति च मे यो च मे कुलयः सक्करयो दिश च मे जगेन गर्भन्ताम् व्रतं च मे तव च मे तप च मे संवत्सर च मे अहोरात्रे ऊर्वशे विरङ्गतने च मे जगेन गर्भन्ताम् एका च मे त्रिश च मे त्रिश च मे पंच च मे पंच च मे सप्त च मे सप्त च मे नव च मे नव च मे एकादश च मे एकादश च मे त्रयोदश च मे त्रयोदश च मे पंचदश च मे पंचदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च मे एकविंशति च मे एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पंचविंशति च मे पंचविंशति च मे शतविंशति च मे शतविंशति च मे नवविंशति च मे नवविंशति च मे एकत्रिंशति च मे एकत्रिंशति च मे त्रयोविंशति च मे त्रयोविंशति ततश्च मे अष्टौ च मे अष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशति च मे विंशति च मे चतुर्विंशति च मे चतुर्विंशति च मे षष्ठाविंशति च मे षष्ठाविंशति च मे द्वात्रिंशति च मे द्वात्रिंशति च मे षड्त्रिंशति च मे षड्त्रिंशति च मे चत्वारिंशति च मे चत्वारिंशति च मे चतुश्चत्वारिंशति च मे चतुश्चत्वारिंशति च मे एकात्वारिंशति च मे येन गर्भन्ताम् त्रिवे च मे त्रिवाट च मे त्रियोयम मे पंचाभि च मे पंचाभि च मे त्रिवत्स च मे त्रिवत्सा च मे त्रिजवाट च मे त्रियोहि च मे जगेन गर्भन्ताम् पटवाट च मे पटोहि च मोक्षा च मे मसा च मे वेय च मे ऋणवा च मे धेनु च मे जगेन गर्भन्ताम् भाजाय स्वाहा भवाय स्वाहा प्रियाय स्वाहा जगवे स्वाहा वसवे स्वाहा रे स्वाहा ये मुक्ताय स्वाहा मुक्ताय वैनकं चिनाय स्वाहा विनकं चिनाय स्वाहा भवनाय स्वाहा भुवनाय स्वाहा भुवनदये स्वाहा विपदये स्वाहा प्रजापतये स्वाहा दीयते राणि तदाजन्त समनमूर्जे स्वाहा विष्टे स्वाहा मुजानां स्वाधिपत्याय आयुर्जयेन पदनां नाणोजगेन पदनां मनोजगेन पदनां मातृजगेन पदनां मातृजगेन पदनां मनोजगेन पदनां आत्माजगेन पदनां ब्रह्माजगेन पदनां मातृजगेन पदनां विज्ञोजगेन पदनां स्तौमश्चाजस्य हरिकचाचाचाट्यातरन्तरं च प्रदेवा अगन्मामृता भूमप्रजापते प्रजाभूमये स्वाहा प्रपदे मनोयजो प्रपदे सामप्राणं प्रपदे सौत्रं तदेवागोजः सौजो मयि प्राणापानो जन्मे चिन्दस्यासुतो हृदयस्य मनसो वात्रणां बृहस्पतिर्वे ददातु सन्नो भवतु भुवनस्य पृथिवी भूर्भुवः स्वाहा ओम कया सचितया वृता कस्वासतो मदान् युष्टावन्तं तथा दृढा सुदारुचेवसु अभिगुण सखीनां दरिद्राणां भवत्सु दिविः कयास्पन्नावता
प्रत्याभिः प्रबद्धसे मृगङ्कयास्तोतिभ्य अभराः इन्द्रो विश्वसराजते सन्नो असुभिपदे सं चतुर्पदे सन्नो मित्रः सं वरुणः सन्नो भवद्रमा सन्नो इन्द्रो बृहस्पति सन्नो विष्णुर्ब्रह्मा सन्नो वातापवतागं सन्न सपतो सन्नो कलिकदेवाप्रजन्यो सम्बन्धुनः सगं रात्रे प्रदीयतां सन्न इन्द्राणि भवतां दोभिः सन्न इन्द्रा वरुणो राधः ब्रह्मा सन्न इन्द्रा भूषणा माधसातो संजो सोमा सुविता संयो सन्नो देवीर्षया भवन्तवेदये संयो रविस्रवन्तुना स्यौना पृथिविनो भवानि च राजिवेदनी जचाना सर्वसप्रता आपो हिषामयो भुवस्तान ऊर्जे दधातना महीरणाय चक्रते जोवा शिवतमो रसद्वारे देहनाव सतीनि पमातरा तस्मा अरङ्गमामुष्याय निद्वता आपो जनिधायो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः वनपदयः शान्तिर्विश्वे देवाः शान्तिर्मशान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि गतेरगुङ्गमा मित्रसमा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मां समीक्षेन तस्य चक्षुषा समीक्षा मयि दधेदगं हमाज्योते सन्दसि लीलसं ज्योते सन्दसि लीलसं मा नमस्ते हरसे सोसुते नमस्ते शिवो नमस्ते अस्मृते नमस्ते तवे नमस्ते वसवियासेता प्रजाभ्यो वयन्नः पशुभ्या सुमित्र्या आपवोकदया सन्तु दुमित्र्या तस्मै सन्तु जो अस्मान् द्वैति यं च वयं दुःखमा तत्त्वदेवैदं वरचाजुप्रवचरापसेम सरदः सतं जीवेम सरदः सतं गृह्णाम सरदः सतं प्रभवाम सरदः सतमदीनाः सतं मोयच सरदः सदातारयं मा स्वस्ति न इन्द्रो वृहस्रवाः स्वस्ति नः भोगा विश्ववेदाः स्वस्ति नस्तारिक्षौ अरिष्टनेमिः स्वस्ति नौ बृहस्पतिर्दधातु मयः पृथिव्यां पयो गदे कुपयो दिव्यान्तरिक्षे पयो भयस्पतिः कलितः सन्तु मयं मा विष्णौ रराटमसि विष्णोः सर्वश्रेष्ठो विष्णोः सूरसि विष्णौ ध्रुवौ शिवैतरवसि विष्णुवित्वा अग्निर्देवता वातो देवता सूर्यो देवता चन्द्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वे नमो नमः भवे भवे नाकि भवे भवस्समा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः रुद्राय नमो रुद्राय नमः कालाय नमः कलविक्रणाय नमो बलाय नमः बलवशमनाय नमो सर्वभूतदाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अथ घोरेभ्यो घोरघोरान्तरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानां सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते मामे अस्तु शिवो शिवो नामासे स्वस्ते पिता नमस्ते अस्तु मामाय गुंसेः निवर्तयां जायुके नाद्याय प्रजननाय भोगाय सुहृदाय सुवीर्याय हरिः ॐ मा विश्वानि देवतावितुलितानि पराशुवा जलवरन्तन्न आशुवद्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनपदयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिः सर्वे का वा एक वेदानां रसो यस्सामा सर्वे का तद्वेदानां अविषिज्यतो शान्तिः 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 भवतु।